श्रियकान्ताय कल्याणनिधये निधयेर्तिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीवेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। सूत सर्वार्थतत्त्वज्ञ सर्ववेदान्त पारग येन चाराधितः सद्यः श्रीमद्वेङ्कटनायकः। भवत्यभीष्ट सर्वार्थ प्रदस्तद्ब्रूहि नो मुने इति पृष्टस्तदा सूतो ध्यात्वा स्वात्मनि तत्क्षणात्। उवाच मुनिशार्दूलान् श्रूयतामिति वै मुनिः अस्ति किञ्चिन्महद्गोप्यं भगवत्प्रीतिकारकम्। पुराशेषेण कथितं कपिलाय महात्मने नाम्नाम् 800 पुण्यं पवित्रं पापनाशनम्। आदाय हेम पद्मानि स्वर्णधी सम्भवानि च ब्रह्मा तु पूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकम्। अष्टोत्तरशतैर्दिव्यैः नामभिर्मुनिपूजितैः स्वाभीष्टं लब्धवान् ब्रह्मा सर्वलोकपितामहः। भवद्भिरपि पद्मैश्च समर्च्यस्तैश्च नामभिः तेषां शेषनखाधीश मानसोल्लासकारिणाम्। नाम्नामष्टशतं वक्ष्ये वेङ्कटाद्रिनिवासिनः आयुरारोग्यदं पुंसां धनधान्यसुखप्रदम्। ज्ञानप्रदं विशेषेण महदैश्वर्यकारकम् अर्चयेन्नामभिर्दिव्यैः वेङ्कटेश पदाङ्कितैः। नाम्नामष्टशतस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोऽनुष्टुप् तथा देवो वेङ्कटेश उदाहृतः। नीलगोक्षीरसम्भूतो बीजम् इत्युच्यते बुधैः श्रीनिवासस्तथा शक्तिः हृदयं वेङ्कटाधिपः। विनियोगस्तदाभीष्ट सिद्ध्यर्थे च निगद्यते। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदृग्गोचरायाथ विष्णवे सततं नमः। सदञ्जनगिरीशाय वृषाद्रिपतये नमः। मेरुपुत्रगिरीशाय सरस्वामितटीजुषे। कुमाराकल्पसेव्याय वज्रदृग्विषयाय च सुवर्चरासुदन्यस्त सैनापत्यभराय च रामाय पद्मनाभाय सदा वायुस्तुताय च त्यक्तवैकुण्ठलोकाय गिरिकुञ्जविहारिणे। हरिचन्दनगोत्रेन्द्र स्वामिने सततं नमः। शङ्कराजन्यनेत्राब्ज विषयाय नमो नमः। वसूपरिचरत्रात्रे कृष्णाय सततं नमः। अब्धिगन्या परिष्वक्त वक्षसे वेङ्कटाय च सनकादिमहायोगि पूजिताय नमो नमः। देवजित्प्रमुखानन्द दैत्यसङ्घ प्रणाशिने श्वेतद्वीपवसन्मुक्त पूजिताङ्घ्रियुगाय च शेषपर्वतरूपत्व प्रकाशनपराय च सानुस्थापितदाक्ष्याय ताक्ष्याचलनिवासिने मायाकूटविमानाय गरुडस्कन्धवासिने अनन्तशिरसे नित्यम् अनन्ताक्षाय ते नमः। अनन्तचरणायाथ श्रीशैलनिलयाय च दामोदराय ते नित्यं नीलमेघनिभाय च ब्रह्मादिदेव दुर्दर्श विश्वरूपाय ते नमः। वैकुण्ठागत सद्धेम विमानान्तर्गताय च अगस्त्याभ्यर्थिताशेषजनदृग्गोचराय च वासुदेवाय हरये तीर्थपञ्चकवासिने वामदेव प्रियायाथ जनकेष्टप्रदाय च मार्कण्डेय महातीर्थजात पुण्यप्रदाय च वाक्पति ब्रह्मधात्रे च चन्द्रलावण्यदायिने नारायण नगेशाय ब्रह्मक्लिप्तोत्सवाय च शङ्खचक्रवरानम्रलसत्करतलाय च द्रवन्मृगमदासक्त विग्रहाय नमो नमः। केशवाय नमो नित्यं नित्ययौवनमूर्तये अर्थितार्थप्रदात्रेश विश्वतीर्थाघहारिणे तीर्थस्वामि सरस्नाथ जनाभीष्टप्रदायिने कुमारधारिकावास स्कन्दाभीष्टप्रदाय च जानुदघ्नसमुद्भूत पोत्रिणे कूर्ममूर्तये किन्नरद्वन्द्वशापान्त प्रदात्रे विभवे नमः। वैखानस मुनिश्रेष्ठ पूजिताय नमो नमः। सिंहाचलनिवासाय श्रीमन्नारायणाय च सद्भक्त नीलकण्ठार्च्य नृसिंहाय नमो नमः। कुमुदाक्षगणश्रेष्ठ सैनापत्यप्रदाय च दुर्मेध प्राणहर्त्रे च श्रीधराय नमो नमः। क्षत्रियान्तकरामाय मत्स्यरूपाय ते नमः। पाण्डवारि प्रहर्त्रे च श्रीकराय नमो नमः। उपत्यका प्रदेशस्थ शङ्करध्यातमूर्तये रुग्माब्ज सरसीकूल लक्ष्मीकृत तपस्विने लसल्लक्ष्मीकराम्भोज दत्तकल्हारकस्रजे सालग्राम निवासाय शुगदृग्गोचराय च नारायणार्थिताशेष जनदृग्विषयाय च मृगया रसिकायाथ वृषभासुरहारिणे अञ्जनागोत्रपदये वृषभाचलवासिने अञ्जनासुतधात्रे च माधवीयाघहारिणे प्रियङ्गुप्रियभक्षाय श्वेतकोलवराय च नीलधेनुपयोधारा सेकदेहोद्भवाय च शङ्करप्रियमित्राय चोणपुत्रप्रियाय च सुधर्मिणी सुचैतन्य प्रदात्रे मधुघातिने कृष्णाख्य विप्रवेदान्त देशिकत्वप्रदाय च वराहाचलनाथाय बलभद्राय ते नमः। त्रिविक्रमाय महते ऋषिकेशाय ते नमः। अच्युताय नमो नित्यं नीलाद्रिनिलयाय च नमः क्षीराब्धिनाथाय वैकुण्ठाचलवासिने मुकुन्दाय नमो नित्यम् अनन्ताय नमो नमः। विरिञ्चाभ्यर्थितानीत सौम्यरूपाय ते नमः। सुवर्णमुखरी स्नात मनुजाभीष्टदायिने हलायुध जगत्तीर्थ समस्त फलदायिने गोविन्दाय नमो नित्यं श्रीनिवासाय ते नमः। अष्टोत्तरशतं नाम्नां चतुर्थ्या नमसान्वितम् यः पठेत् शृणुयान् नित्यं श्रद्धा भक्ति समन्वितः तस्य श्रीवेङ्कटेशस्तु प्रसन्नो भवति ध्रुवम्। अर्चनायां विशेषेण ग्राह्यमष्टोत्तरं शतम्। वेङ्कटेशाभिधेयैः यो वेङ्कटाद्रिनिवासिनम् अर्चयेन्नामभिस्तस्य फलं मुक्तिर्न संशयः। गोपनीयमिदं स्तोत्रं सर्वेषां न प्रकाशयेत् श्रद्धा भक्तियुजामेव दापयेन्नाम सङ्ग्रहम्। इति शेषेण कथितं कपिलाय महात्मने कपिलाख्य महायोगि सकाशात्तु मया श्रुतम्। तदुक्तं भवतामद्य सत्यप्रीतिकरं हरेः। तदुक्तं भवतामद्य सत्यप्रीतिकरं हरेः।